मन्दिरस्य अन्तः मूर्ति अस्ति मन्दिरतः बहिः भिक्षुकः अस्ति मन्दिरमस्ति मन्दिरस्य अन्तः मूर्ति अस्ति मन्दिरतः बहिः भिक्षुकः अस्ति हाँ एकवारं वदामः अन्तः बहिः अन्तः बहिः मन्दिरस्य अन्तः कः अस्ति मन्दिरस्य अन्तः मूर्ति अस्ति इतोपि किम् अस्ति मन्दिर कुत्र अस्ति ब्रह्मचारी ब्रह्मचारी अस्ति अंतर मीन्स अंदर हाँ ठीक है अंतर का मतलब आखिर का मिलता है अंत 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 अंतर वदतु वाक्यं मंदिरस्य गृहस्य अन्तः महिला अस्ति माता अस्ति समुद्रस्य अन्तः नौका अस्ति हाँ पाठशालायाः अन्तः छात्रः अस्ति मन्दिरस्य अन्तः कृष्ण अस्ति उत्तमं मन्दिरतः बहिः भक्तः मन्दिरस्य अन्तः भक्तः अस्ति मन्दिरतः बहिः यानम् अस्ति मार्गः अस्ति भवनम् अस्ति भिक्षुकः अस्ति या द्विचक्रिकायानम् अस्ति किमपि सर्वं बहिः अस्ति हाँ अन्यत् अन्तः बहिः आज कल नहीं था मन्दिरतः बहिः सेवकः अस्ति हाँ भवती अन्तः बहिः गृहस्य अन्तः सङ्गणकम् अस्ति बहिः गृहतः बहिः वाहनम् अस्ति हाँ समुद्रस्य अन्तः मत्स्य अस्ति समुद्रस्य बाह्य बहिः मनुष्यः अस्ति नद्याः अन्तः मीनः अस्ति बहिः नौका कथं भविष्यति बहिः सिकता अस्ति सिकता हाँ नौका तु समुद्रे अस्ति समुद्रस्य अन्तः सिकता संगणकं कंप्यूटर हाँ वाटिकायाः अन्तः पुष्पम् अस्ति वाटिकातः बहिः नाट्यगृहस्य अन्तः नटः नटी च अस्ति कुत्र नाटकतः बहिः एकवारं वदामः स्य अन्तः तः बहिः रङ्गमञ्चस्य अन्तः गृहस्य अन्तः समुद्रस्य अन्तः किन्तु समुद्रतः बहिः हाँ एकवारं अन्तः बहिः कक्षा पूर्णा अस्ति इदानीं कक्षा पूर्णा अस्ति षड्वादने रिक्ता आसीत् कोई नहीं था कक्षा इदानीं पूर्णा अस्ति षड्वादने रिक्ता आसीत् आसन्दः रिक्तः अस्ति आसन्दः पूर्णः अस्ति चषकः पूर्णः अस्ति द्रोणी पूर्णा अस्ति पूर्णा किमस्ति जलरूपी पूर्णा अस्ति उत्तमम्
पूर्णः अस्ति कृष्णः पूर्णः कृष्णः गुणेन पूर्णं किं कृष्णः गुणेन पूर्णम् अस्ति अच्छा गुणवान् अस्ति इतोपि समुद्रजलेन पूर्णः हाँ समुद्रः पूर्णः अस्ति नदी इदानीं जले इदानीं नदी पूर्णा नहीं है अभी तो खाली हो गई इदानीं रिक्ता अस्ति वर्षाकाले पूर्णा भवति ग्रीष्मकाले रिक्ता भवति भोजनसमये स्थालिका पूर्णा आसीत् अनन्तरं रिक्ता भवति प्रातः 5 रेलयानं रिक्तम् अस्ति 7 पूर्णं भवति बसयानं रात्रौ 12 बसयानं रिक्तम् अस्ति 10 पूर्णमस्ति तथा अन्यत् शिबिरम् आगच्छामः शिबिरतः पूर्वं मस्तिष्कः रिक्तः आसीत् अनन्तरं किंचित फिर भी रिक्त हो गया सभागृहं क्या है उसका अस्तु सभागृहं पूर्णम् एकवारं वदामः पूर्णं रिक्तं पूर्णं रिक्तं पूर्णः रिक्तः पूर्णः रिक्तः पूर्णा रिक्ता पूर्णा रिक्ता शिबिरं कुर्मः शिबिरस्य आरम्भे शिबिरस्य आरम्भे शिबिरगीतमस्ति शिबिरस्य अन्ते एकः मन्त्रः अस्ति शिबिरस्य आरम्भे शिबिरस्य अन्ते एकवारम् आरम्भे अन्ते आरम्भे अन्ते दिनस्य आरम्भे सूर्योदयः भवति दिनमस्ति दिनस्य आरम्भे सूर्योदयः अस्ति दिनस्य अन्ते सूर्यास्तः अस्ति दिनस्य आरम्भे फ्रेश ताजा रहते नूतनमस्ति दिनस्य अन्ते श्रान्तः श्रान्तः अस्ति भवामि भविष्यामि दिनस्य आरम्भे दिनस्य आरम्भे प्रकाशः अस्ति दिनस्य अन्ते अंधकारः तथा वर्षस्य आरम्भे किं भवति चैत्रमासः वर्षस्य आरम्भे चैत्रमासः अन्ते फाल्गुनमासः सप्ताहस्य आरम्भे रविवासरः शनिवासरः दिनस्य आरम्भे धातु प्रापि अच्छा यानि भवन्ति अन्ते न भवति उत्तमं जीवनस्य आरम्भे बाल्यावस्था अस्ति उत्तमं शिशु अवस्था अस्ति जीवनस्य अन्तकाले वृद्धावस्था अन्ते आरम्भे शिशु अवस्था अन्ते वृद्धावस्था शिबिरस्य आरम्भे गीतम् अस्ति अन्ते प्रसादमस्ति आरम्भे अन्ते पूजा कुर्वन्ति सर्वे पूजां कुर्वन्ति उत्तमम् अच्छा भोजनमस्ति तथा पूजा कुर्वन्ति पूजायाः आरम्भे किमस्ति पूजायाः अन्ते पुष्पमन्त्रपुष्पाञ्जलिः तथा आरम्भे उत्तमम् अन्यत् अहम् एकवारं
उत्तमम् इतोपि अहं संस्कृतं पठितवान् संस्कृतं पठितवान् इतोपि पठिष्यामि अहं पुस्तकं पठितवती इतोपि पठिष्यामि है कोई बोलने वाला इतोपि बताओ पठति इतोपि पठिष्यामि अहं पठामि इतोपि पठिष्यामि गतवती सर अहं वदामि क्या बोला था अहं श्लोकं श्लोकं शृणोमि इतोपि श्लोकं श्रोष्यामि शृणोमि खादितवती वदतु इतोपि कुर्ची इत्युक्ते आसन्दः कुर्ची इत्युक्ते आसन्दः रोड इत्युक्ते मार्गः बिल्डिंग इत्युक्ते भवनं क्लास इत्युक्ते जलकूपी उत्तमम् काच अपना है स्यूता हाँ हत्ती इत्युक्ते गजः टीचर इत्युक्ते शिक्षक अस्तु मस्तिष्कः इत्युक्ते ज्ञान मस्तिष्क इत्युक्ते ज्ञान न सर इत्युक्ते मस्तिष्कः फूल इत्युक्ते पुष्पं जो आता है उसको ये मत करो वस्त्र लोटस इत्युक्ते पंकज लोटस कमल इत्युक्ते पंकजः जो हमारे पास नहीं उसको अंग्रेजी में बोल सकते हो वृक्ष पेड़ इत्युक्ते वृक्ष नयन इत्युक्ते नेत्र नयनम नयनम इत्युक्ते वो भी संस्कृत है नयनम ब्लू भी होता है कल ब्लू भी बोला था पुष्प ये ब्लू है ये नयन है कृष्ण लड़की इत्युक्ते बालिका शिक्षक इत्युक्ते ज्ञानं शिक्षक इत्युक्ते ज्ञानं कुर्ची शिक्षक इत्युक्ते शिक्षक इत्युक्ते ज्ञानं बैठना इत्युक्ते उपविशति उपवेशनम् मतलब कलम इत्युक्ते लेखनी इत्युक्ते पुस्तकम् हाँ उठना इत्युक्ते हाँ उठना इत्युक्ते उत्तिष्ठामि उत्तिष्ठामि हाँ बॉटल इत्युक्ते जलकूपी जलकूपी इसमें बोले इसका मतलब क्या कृष्णा इत्युक्ते उत्तिष्ठामि उठना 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 तो कृष्णा कृष्णा ने उठना वदतु इत्युक्ते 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 छत्रं कदा स्वीकुर्वन्ति औषधं कदा स्वीकुर्वन्ति औषधं कदा स्वीकुर्वन्ति
अस्ति भूख अस्ति बुभुक्षा अस्ति इच्छा अस्ति चेत् खादामि पिपासा इच्छा पिपासा चेत् पिबामि पिपासा अस्ति चेत् पिबामि नो चेत् न पिबामि न उत्तमम् इच्छा अस्ति चेत् चेत् संस्कृतं पठामि न चेत् उपनेत्रम् अस्ति चेत् पठामि नो चेत् न पठामि न पठामि नो चेत् न पठामि अन्यत् नो चेत् विद्युत् अस्ति चेत् पठामि विद्युत् अस्ति अच्छा विद्युत् अस्ति चेत् आरम्भं कुर्मः नो चेत् न कुर्मः जिज्ञासा अस्ति चेत् संस्कृतं पठामि नो चेत् हाँ तो वो भी बोल रहे हैं अन्यत् बघायला काय म्हणतात पश्चाते पश्यामि पश्चामी असती पश्चामी म्हणजे बघायला दिसत असेल तर मला उपनेत्र नको आहे पण दिसत द्रष्टुं शक्नोमि चेत् उपनेत्रं न धरामि नो चेत् धरामि नद्या अस्ति चेत् नदी अस्ति चेत् तरणं करिष्यामि नो चेत् जलम अस्ति चेत् तरणं करिष्यते नदी होगी तो उसमें पानी नहीं लगेगा तो कैसे उष्णता अस्ति चेत् व्यजनं चालयामि नो चेत् न चालयामि रेलयानम् अस्ति चेत् यामि रेलयात्रा अस्ति चेत् यात्रा करोमि नो चेत् नो करोमि रेलयानम् अस्ति चेत् यात्रां करोमि नो चेत् न करोमि रुचि अस्ति न शृणोमि विमानं टिकेट् अस्ति चिटिका विमानं आरक्षणम् अस्ति चेत् चिटिका अस्ति चेत् प्रवासं करोमि प्रवासं करोमि नो चेत् न करोमि भ्रमणभाष चेत् दूरभाष करोमि न चेत् न करोमि द्वारं चेत् गच्छामि नो चेत् न गच्छामि प्राणायाम अस्ति चेत् जीवनमस्ति नो चेत् नास्ति चेत् नो चेत् चेत् नो चेत् अहम् एकवारं पूजां करोमि भवन्तः एकवारं किं कुर्वन्ति एकवारं स्नानं उत्तमम् एकवारम् अहम् एकवारं दन्तमञ्जनं करोमि दन्तधावनं करोमि धावनं दन्तधावनम् अहम् एकवारं मन्दिरम् आगच्छामि वा गच्छामि अहम् एकवारं दर्शनं करोमि उत्तमम् एकवारं भोजनं अहम् एकवारं पहले एक बार बोलो उसके बाद एक बार क्रीडामि स्विमिंग तरण ऐसे बोलो एक बार स्विमिंग करो जपम करो हाँ अहम् एकवारं शयनं करोमि उत्तम संस्कृत संस्कृतम गीता अहम् एकवारं कीर्तनं करोमि उत्तम उत्तम चित्र निर्माणं करोमि गायनं करोमि अहं द्विवारं स्नानं करोमि प्रातः एकवारं रात्रौ एकवारं
द्विवारं शयनं करोमि। अच्छा जपं करोमि। हाँ द्विवारं उत्तमं द्विवारं दानं मैं मेरा अकाउंट देता हूँ। भोजनं पचामि। प्रार्थनां करोमि। हाँ संस्कृतं पठामि। पत्रं पठामि। द्विवारं ध्यानं करोमि। उत्तमं दन्तधावनं गायनं हाँ अच्छा त्रिवारं किं कुर्वन्ति त्रिवारम् अहं त्रिवारं भोजनं करोमि प्रातः 8 वादने मध्याह्ने 1 वादने रात्रौ 10 वादने अपि जल्दी वदतु त्रिवारं प्रार्थना करो। अच्छा कैसे पूजा हम त्रिवारं स्नानं करोमि। अच्छा बस ठीक है उत्तम हाँ एक वदन्तु एकवारं द्विवारं त्रिवारं बहुवारं वारं वारं धोबी अस्ति धोबी सः वारं वारं वस्त्र प्रक्षालनं करोति पिपीलिका जानाति पिपीलिका चिठी पिपीलिका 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 हाँ चिठी चिठी पिपीलिका वारं वारं प्रयत्नं करोति त्रिवारं वस्त्र प्रक्षालयति हाँ वस्त्रं मर्कटः कूर्दनं करोति वारं वारं कूर्दति अहं वारं वारं जलं पिबामि अहं गृहेण वारं वारम् आगच्छामि गच्छामि। पिता वारं वारं ताडयति हाँ जपं करो अच्छा धनं ददाति हाँ एकवारं द्विवारं हाँ उसको पूछना क्यों 17 मतलब एवमेव योजनीयम् एकवारं द्विवारं तथा पठति परीक्षा ये भवान् कदा पठति भवान् कदा पठति पाठशाला कदा पठति पाठशाला मुझे नहीं पता है भवान् कदा पठति सप्तवादने पठति भवती मन्दिरं कदा गच्छति कदा गच्छति कति वारं वदामि दर्शनम् आवश्यकम् अतः मन्दिरं गच्छामि अहं मन्दिरं गच्छामि यतः दर्शनम्
गच्छामि अहं विद्यालयं गच्छामि यतः ज्ञानम् आवश्यकं स्पष्टं स्वच्छता आवश्यकी अतः स्नानं करोमि अहं स्नानं करोमि यतः स्वच्छता आवश्यकी अतः अतः यतः अतः यतः सबसे आसान तरीका एक वाक्य है एक वाक्य को उल्टा करके केवल अतः के स्थान पर यतः बस वदन्तु परीक्षा अस्ति अतः छात्राः पठन्ति छात्राः पठन्ति यतः परीक्षा अस्ति माता वदति अतः करोमि अहं करोमि यतः माता वदति स्पष्टं तथा संस्कृतम् आवश्यकम् अतः पठामि अहं पठामि यतः संस्कृतम् आवश्यकम् उत्तमम् अतः स्वास्थ्यम् आवश्यकं यतः व्यायामं करोमि स्वास्थ्यम् आवश्यकम् अतः व्यायामं करोमि अहं व्यायामं करोमि यतः स्वास्थ्यम् आवश्यकम् स्वच्छता आवश्यकम् इति दन्तधावनम् अतः दन्तधावनं करोमि अहं दन्तधावनं करोमि यतः स्वच्छता आवश्यकी वेतन आवश्यकम् अतः गच्छामि कार्यालयं गच्छामि कार्यालयं गच्छामि यतः वेतनम् आवश्यकम् श्रवणम् आवश्यकम् अतः रुग्णम् औषधं रुग्णः अस्ति अतः औषधं स्वीकरोति रुग्णः अस्ति अतः औषधं स्वीकरोति औषधं स्वीकरोति औषधं स्वीकरोति यतः रुग्णः अतः यतः यद्यपि बुभुक्षा अस्ति तथापि न खादामि यद्यपि तपस्वी अस्ति तथापि तपं न करोति यद्यपि तथापि यद्यपि धनिकः अस्ति तथापि न दर्शयति यद्यपि छात्रः अस्ति तथापि न पठति यद्यपि शिक्षकः अस्ति तथापि न पाठयति यद्यपि तथापि यद्यपि तथापि ओके यद्यपि रुग्णः अस्ति तथापि औषधं न स्वीकरोति उत्तमम् यद्यपि कार्यालये अस्ति तथापि न गच्छामि यद्यपि छात्रः अस्ति तथापि कार्यालयं तथापि यद्यपि ज्ञानम् अस्ति तथापि न ददाति अच्छा उत्तमम् तथापि जलं न पिबामि यद्यपि जपम् आवश्यकं तथापि न करोमि यद्यपि जपम् आवश्यकं तथापि न करोमि अस्तु अन्यत् तथापि धनम् अस्ति तथापि यद्यपि यद्यपि धनम् अस्ति यद्यपि वाहनमस्ति तथापि चालनं गच्छामि हाँ यद्यपि वाहनमस्ति तथापि पद्भ्यां गच्छामि पद्भ्यां गच्छामि यद्यपि दूरदर्शनम् अस्ति तथापि न पश्यामि वाह त्याचा एक्झॅक्ट अर्थ काय यद्यपि आणि तथापि असलं तरी सुद्धा पानकं यद्यपि पानकमस्ति तथापि न पिबामि ते असून सुद्धा मी पिणार नाही तथा यद्यपि देवनागरी मातृभाषा अस्ति देशभाषा अस्ति तो भी इंग्लिश में बोलती है देवनागरी लिपि है भाषा नहीं मतलब हिंदी भाषा यद्यपि संस्कृत भाषा अस्ति तथापि आंग्लं वदति यद्यपि जानाति यद्यपि स जानाति न वदति तथापि आंग्लं वदति यद्यपि संस्कृतं जानाति तथापि आंग्लं वदति यद्यपि कपाटिकायां शाटिका अस्ति तथापि शाटिका न धरति
यः तत्र अस्ति सः कृष्णः। यः सीतायाः पतिः सः रामः। कः रामः? यः सीतायाः पतिः सः रामः। यः पाठयति सः शिक्षकः। यह पढ़ती जो सिखा रहा है वो शिक्षक। यह पाठयति सः शिक्षकः। किन्तु महिला यास्य पुत्रः दशरथस्य पुत्रः सः रामः। लेकिन ये लड़कियों का काम था या सा सीता। सुभद्रायाः पतिः सः अर्जुनः। उत्तमम्। पौरव्याः पौर्णिमा अस्ति वा? क्या नाम है आपका? पौलोम्याः नदी नद्याः पौलोमी पुत्री सा ईशा। यः यशोदायाः पुत्रः सः कृष्णः। यः सः भारतीयः। उत्तमम्। यः रामस्य गुरुः सः सः वसिष्ठः। या दक्षिणतः उपविष्टवती। या दक्षिणतः सा मंगला। सा मंगला। सः कृष्णः यः कृष्णः सः सर्वश्रेष्ठः। जो कृष्ण है सर्वश्रेष्ठ। यह तत्र अस्ति जो सर्वश्रेष्ठ है वो कृष्ण है, ऐसा बोलना है। यह तत्र अस्ति सर्वप्रभुपाद। हाँ उत्तम। यहाँ तत्र अस्ति सर्वप्रभुपाद। यः सर्वश्रेष्ठः सः कृष्णः। कृष्ण। यह लवत्य पितामह ताज भी दशरथ। यह लवत्य पितामह सा दशरथ। हाँ या युवती सा सखी। या युवती सा सखी। या वृद्धः सा। यः पाण्डवस्य पत्नी सा द्रौपदी। या पांडवानां पत्नी सा द्रौपदी। या तत्र उपविशति सा मम माता। हाँ यः संस्कृतस्य शिक्षण सः कृष्णः। यह संस्कृतस्य शिक्षकः सः। या यः सः यः सः या सा या सा यत् तत् यत् तत्र अस्ति तद् व्यजनम्। यत् तत्र अस्ति तद् व्यजनम्। यत् धरामि तद् वस्त्रम्। यत् धरामि तद् उपनेत्रम्। येन पश्यामि तद् नेत्रम्। अभिनेताय या समयं दर्शयति सा। हाँ नपुंसकलिङ्गे। यद् वृक्षे अस्ति तत् फलम्। यद् वृक्षे अस्ति तत् पुष्पम्। यद् मस्तिष्के भवति तत् ज्ञानम्। हाँ जे डोक्यात असते ज्ञान। यद् ग्रंथालये अस्ति तत् पुस्तकम्। जिथे वृक्ष आहे तिथे पुष्प आहे. जे झाडावर असते ते फुले. जे झाडावर असते ते फुल. हाँ यद् नद्याम् अस्ति तत् जलम्. यत् चित्रं यः चित्रकर्षकः अस्ति सः. यः चित्रं कर्षयति सः चित्रकर्षकः. चित्रं कर्षयति सः चित्रकर्षकः. यद् जलकूप्याम् अस्ति तत् जलम्. यः तत्र अस्ति सः दीपः.
यत् कर्मं तत् शृणोमि येन शृणोमि सः कर्णः यः तत्र अस्ति सः व्यजनं यत् तत्र अस्ति तत् व्यजनं यः तत्र समुद्र तत् नौका हे तुम्ही जसं म्हणालात हे जे झाड आहे ते फुलाचं उदाहरण दिलं त्याप्रमाणे तुम्ही म्हटलं की हे समुद्र जे झाडावर असतं ते फुल आहे मग तसं मी म्हणते ते हे समुद्रात आहे तर हा या समुद्रे अस्ति सा नौका यत् उपविश्यामि यत्र उपविशामि उपविश्यामि सः आसन्दः नहीं सः नहीं तत् होगा यत् उपविश्यामि आसन्दः तत् आसन्दः सः आसन्दः सः आसन्दः पुल्लिंग है हाँ घट से लेने तो पुल्लिंग है हाँ यह सः या सा या सा यत् तत् कति पाण्डवाः कृष्णस्य कति भ्रातरः कृष्णस्य एकः कति कौरवाः शतं कौरवाः कति कौरवाः शतं कौरवाः दशरथस्य कति पुत्राः चत्वारः पुत्राः कति पुत्राः चत्वारः पुत्राः रावणस्य कति पुत्राः एकलक्ष पुत्राः कति किन्तु समुद्रे कियत् जलमस्ति यस्य गणना कुर्मः यस्य गणना भवति तत्र कति इति प्रश्नः भवति तत्र यस्य गणना कुर्मः गणना गणना उसको गुजराती में क्या होता है इसको गणत्री गणना कुर्मः तत्र कति इति प्रश्नः कति इति प्रश्नः यस्य गणना न भवति तत्र कियत् सीता कियती सुंदरी आसीत् सीता कियती सुंदरी आसीत् रामः कियत् शूरः आसीत् रामः कियत् शूरः आसीत् कति शूर अस्ति कियत् शूरः कृष्णः कियत् सुन्दरः अस्ति कति उंगलियां हाँ हस्ते कति अङ्गुल्यः सन्ति हाँ अत्र कति द्वाराणि सन्ति हाँ केशः कति सन्ति कति शीतलम् अस्ति कियत् मधुरम् अस्ति कियत् कटुः अस्ति कियत् तिक्तम् अस्ति कति आसन्दाः सन्ति मुझे ये पता है कि बीच रहता है उस पे बहुत सारे कैसे बोले सेतुः उपरि कति कङ्कणानि सन्ति कणानि सन्ति कणानि कियत् ब्रिड्ज् आकाशे कति तारकाः सन्ति आम्हाला एक सांगा ना प्रश्न विचारताना तो की हे जरा रिपीट करा कः शिक्षकः कः शिक्षकः सः शिक्षकः का महिला स्पष्टं कः का किं द्वारं तद्वारं किं द्वारं तद्द्वारं द्वारं कुत्र अस्ति कुत्र शिक्षकः कुत्र अस्ति उत्तरमराठी चित्रं है कुत्र कुत्र इति प्रश्नः कति अङ्गुल्यः कति किं कुत्र कति अहं पञ्चवादने उत्तिष्ठामि कदा उत्तिष्ठामि पञ्चवादने उत्तिष्ठामि कति किं कुत्र कति कदा किं किं कुत्र कति कदा अहम् इतः तत्र गच्छामि कुतः इतः गोवातः कोल्हापुरम् आगच्छामि कुतः गोवातः कुतः किमर्थं मन्दिरं गच्छन्ति दर्शनार्थं गच्छामि किं कुत्र कति कदा कुतः अश्वः कथं धावति शीघ्रं धावति कथं धावति शिक्षकः कथं वदति
कुत्र कति कदा कुतः कथं किमर्थं किमर्थम के पहले कदा कथम उसके पहले क्या था? कदा कुतः कुतः इतः ततः हाँ हरि ओम भवत्याः देशः कः भवतः देशः कः भवतः देशः कः भारतः अस्माकं देशः भारतः अस्माकं देशः अस्माकं हमारा अस्माकं मातृभाषा संस्कृत हिंदी केवल उत्तर प्रदेश में चलती है अस्माकं मातृभाषा मराठी भवतः अस्माकं मातृभाषा अस्माकं मातृभाषा गुजराती उत्तम उत्तम बांग्ला अस्माकं मातृभाषा गुजराती हाँ तो गुजराती वाचो अस्माकं मातृभाषा मलयाळम हाँ अस्माकं मातृभाषा उत्तम इदानीं देवः अस्माकं देवः अस्माकं ग्रामदेवता महिमाता अस्माकं ग्रामदेवता महिमाता भवतः अस्माकं ग्रामदेवता अस्माकं ग्रामदेवता मुरैमा अस्माकं ग्रामदेवता वज्रेश्वर उत्तमम् अस्माकं ग्रामदेवता चामुण्डा अस्माकं ग्रामदेवता शीतलामाता शीतलामाता अस्माकं मातृदेवता मीनगुळतिका उत्तमम् ग्रामदेवता ग्रामदेवता दीर्घ अस्ति एकः ध्वनि कति शिक्षकाः एकः शिक्षकः एकः छात्रः एकः चषकः किन्तु महिला एका महिला छात्रा शिक्षिका व्यजनम् एकं व्यजनम् इदानीं भेदः अस्ति अत्र एकः पुरुषः एका महिला एकं व्यजनं तथा एकमेकम् एकः एकं मृदुला एका मुद्रा एकः शिक्षकः एकं शीतव्यजनम् उत्तमम् एका स्त्री उत्तमम् एकं मापिका एका मापिका एकं चित्रम् उत्तमम् एकः ब्रह्मचर्य एकं जलधमी एकं घटी एका घटी एका जलकूपिका उत्तमम् कूपी एकं चित्रकर्षकः एकः चित्रकर्षकः एका वर्णान् एकं पर्णम् एकं लेखिका एका चित्रद्वयमस्ति चित्रद्वयम् अस्ति शिक्षकः एकः शिक्षकः एकः शिक्षकः शिक्षकद्वयमस्ति व्यजनमस्ति व्यजनद्वयम् अस्ति बालिका एका बालिका बालिका द्वयम् अस्ति तथा द्वयं पुरुषद्वयम् अस्ति नेत्रद्वयम् अस्ति कर्णद्वयम् अस्ति नेत्रद्वयम् जो जानता वो हाथ ऊपर नलिका हस्तद्वयम् चरणद्वयम् भ्रूद्वयम् रामदक्षिणद्वयं भ्राता अस्ति भ्राताद्वयम् बहुत बोल रहे हैं चरणद्वयम् पुत्रद्वयम् सन्ततिद्वयम् हस्तद्वयम् अस्ति आसन्दद्वयम् अस्ति उपनेत्रद्वयम्
द्वयमस्ति हा इदानीं त्रयः देवताः ब्रह्म विष्णु महेश्वर त्रयः देवताः किन्तु महिलाः तिस्रः महिलाः दशरथस्य तिस्रः पत्न्यः तिस्रः नद्यः गङ्गा सरस्वती त्रीणि व्यजनानि तिस्रः बालिकाः उत्तमं शिवस्य त्रीणि नेत्राणि हा सिद्धेशः त्रिपत्राणि त्रीणि पर्णानि त्रीणि शीतव्यजनानि भावचित्राणि दण्डाः त्रयः दण्डाः हा शिवस्य त्रीणि नेत्राणि त्रीणि भुजा तिस्रः भुजाः त्रीणि नेत्राणि हा अन्यत् ध्वनिवर्धकः पिञ्जः त्रयः पिञ्जाः सन्ति त्रयः ध्वनि क्षेपक हाँ ये ध्वनि क्षेपक है और ध्वनिवर्धक ध्वनि क्षेपकः सः ध्वनिवर्धकः अतः त्रीणि व्यजनम् आसीत् त्रीणि व्यजनानि सन्ति अत्र त्रीणि व्यजनानि सन्ति त्रयः पुत्राः सन्ति त्रयः स्यूताः सन्ति हाँ एकवारं वदामः चत्वारः चतस्रः चत्वारि हाँ एकवारं एकः एका एकं एकः एका एकं द्वयं त्रयः तिस्रः त्रीणि चत्वारः चतस्रः चत्वारि चतस्रः चत्वारि व्यजनानि सन्ति चतस्रस्य महिला अस्ति चतस्रः महिलाः सन्ति दशरथस्य चत्वारः पुत्राः सन्ति चत्वारि द्वाराणि सन्ति सर मुद्रा सिंहमुद्रा राजमुद्रा चत्वारि व्यजनानि सन्ति भावचित्रं बोलते हैं चत्वारः दशरथस्य जनकस्य चतस्रः कन्याः सन्ति चत्वारः चरणाः कैसे मालूम पड़ेगा कि इसको एक है ये स्त्री ने पता नहीं चलेगा क्योंकि कब से आप बता रहे थे कि ये स्त्री की पुलिस और ये तो हम लोग को कब पता चलेगा जब बोलेंगे तभी बोलेंगे लेकिन
स्तंभः स्तंभः हाँ एकवारं वदामः एकः एका एका एकम् एकः एका एकं द्वयं त्रयः तिस्रः त्रीणि चत्वारः चतस्रः चत्वारि इदानीं चिन्तयन्तु एकः भिक्षुकः द्वारे आगतः एकः भिक्षुकः द्वारे आगतवान् तर्हि मया किं करणीयं मया किं करणीयं मया दानं दातव्यं मया दानं दातव्यं दातव्यं मुझे देना चाहिए मया किं करणीयं मया दानं करणीयम् अच्छा मुझे देना चाहिए दातव्य देना चाहिए हाँ मुझे देना चाहिए तथा मया पूजा करणीया मया पूजनं करणीयं मया नमस्कारं करणीयं तथा हाँ भिक्षुकः अतिथिदेवो भव पाचनीयं वा दातव्यम् अन्नदानं करणीयम् अन्नदानं करणीयं जलपानं करणीयं देना चाहिए कि पीना चाहिए देना चाहिए जलदानं करणीयं वस्त्रदानं करणीयं जपं करणीयं मया जपं करणीयं मया दानं दातव्यं मया कर्म करणीयं हाँ मया कर्मं करणीयं मया भूमिदानं करणीयं मया भूमिदानं करणीयम् अन्यत् भोजनं दातव्यं भोजनं दातव्यम् उत्तमम् हाँ धनदानं करणीयम् अन्यत् मया जलं पातव्यं जलपानं करणीयं सामान्यं जलपानं करणीयम् अन्यत् किं किं करणीयं दूधपानं करणीयं दुग्धपानं स्नानं करणीयं निद्रा शयनं करणीयं भवती आगच्छतु आगच्छतु अत्र चिन्तयन्तु भवती का अस्ति भवती का किं कार्यं करोति वित्तीय सलाह समझ गया हाँ प्रश्नं कुर्वन्तु उत्तरं यच्छतु भवन्तः प्रश्नं कुर्वन्ति एषा उत्तरं ददाति भवती किं करोति कार्यालये कार्यं करोति कुत्र कार्यं करोति कुत्र अहं मुम्बै पोर्टस् हाँ चिन्ता नास्ति कार्य करोति हाँ तत्र कार्यं करोति करोति किल तत्र हाँ मुझे समझ में आना चाहिए पता नहीं वही बोल भवत्याः कार्यालयः कुत्र अस्ति मम कार्यालयः बलाढ्य स्टेट् हाँ तत्र अस्ति भवती कार्यालय सब कार्यालय का बाकी उसका कुछ नहीं है घर में
इदानीं भवान् किं कार्यं करोति? अच्छा, जानते हैं उड़न मध्ये? हाँ उड़न ट्रांसपोर्ट अस्ति महोदयस्य। प्रश्नं कुर्वन्तु। भवतः नाम किं? भवान् किं करोति? हम कार्यं करोति कार्यं करोमि। कार्यं करोमि करोमि। भवतः नाम किं? मम नाम राकेश उत्तमम्। कदा? मम कार्यालये मम कार्यालये दशवादने अस्ति। दशवादने अस्ति हाँ। कदा गच्छति? अहं मन्दिरम् अष्टवादने गच्छामि। समिधस्य कृते कोई प्रश्न है? हाँ? अच्छा, भवान् गीतं करोति वा? भवान् गीतं करोति वा? अहं गीतं गीतं करोति। भवान् अत्र किं करोति? किं करोति? भवान् किं करोति? भाषणं करोति पुत्रभाषा अस्ति। मातृभाषा का? अच्छा, भवान् कति भाषाः जानन्ति? अहं हिंदी अंग्रेजी गुजराती मराठी पंजाबी संस्कृतं वदति अरे बाप रे इदानीम् अहं सामान्य शिक्षकः। प्रश्नः? मम ग्रामः मादळमोहि। कुत्र अस्ति? मादळमोहि मराठवाडायाम् अस्ति। आगच्छति वा? आगच्छति किमर्थं? अहं विद्यायाः भारतं कर्तुं संस्कृतं पठामि। अभिप्रेरणा? कः करोति? उपरवाला। मम अभिप्रेरणा अहं 11 वादने पठामि। 11 12 पर्यन्तम् अध्ययनं। भवान् किं पठितवान्? अहं BA पठितवान्। इदानीम् आचार्यमध्ये अस्मि। अहं संस्कृतं पठामि। भवान् अद्य अल्पवस्त्रं का वस्त्रं पूरा
नया नया मॉडल है नंतर भवतः अन्यान् पाठयति एतेन विस्तारः भविष्यति तथा अस्ति हा अन्यत् एका सामान्य क्रीडा अस्ति सामान्य पूर्वतः भवान् संस्कृतं जानाति न पूर्वम् अहं न जानामि स्म इदानीं जानामि इदानीं मयि संस्कृतं जानामि पूर्वं इतः पूर्वं न जानामि स्म इदानीं जानामि एका सामान्य क्रीडा अस्ति एकं द्वे त्रीणि चत्वारि पञ्च नव दश एकादश द्वादश चतुर्दश पंचदश षोडश षोडश सप्तदश अष्टादश सप्तदश किल सप्तदश अष्टादश नवदश विंशतिः विंशतिः सप्तविंशतिः अष्टाविंशतिः अस्तु अष्टाविंशतिः एकश्वासेन संस्कृत यथा गणना कुर्मः यथा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पंचविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् ऐसे बोलना है एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षष्टिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः द्विशतिः मया प्रयत्नं करणीयः एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश नवदश विंशतिः एकविंशतिः द्विविंशतिः त्रयोविंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः सामान्य हास्यगणिका अस्ति त्रयः
सः वदति अस्तु अहं गच्छामि किन्तु मम एकः नियमः अस्ति तर्हि यदि भवन्तः अहं यावत्पर्यन्तं न गच्छामि प्रति तावत्पर्यन्तं भोजनस्य स्पर्शमपि न कुर्वन्ति भोजनस्य स्पर्शमपि न करिष्यन्ति तर्हि सः गच्छति अनन्तरं गृहं गच्छति 1 घण्टा भवति सः न आगच्छति घण्टाद्वयं भवति तथापि सः न आगच्छति 3 घण्टा अपि गच्छति दिनमपि गच्छति सः न आगच्छति सायङ्काले ते वदन्ति एकः वदति द्वयम् एषः नष्टः भविष्यति खादामः तर्हि सः एवं स्पर्शं कुर्वन् आसीत् तदा सः वृक्षस्य पृष्ठतः आगच्छति सः वदति यदि भवन्तः एतत् करिष्यन्ति तर्हि अहं न गच्छामि अस्तु जिसको समझना है वो समझ में आएगा जिसको परमानंद माधव अस्तु एका सामान्य कथा अस्ति एकायाः महिलायाः 4 पुत्राः आसन् तत्र एकस्मिन् दिने किं भवति तस्याः यत् राज्यम् आसीत् राज्यस्य उपरि आक्रमणं भवति किं भवति आक्रमणं भवति किन्तु राजा वदति मम सैन्यं न्यूनमस्ति तर्हि ग्रामे ये युवकाः सन्ति तरुणाः युवकाः ये सन्ति ते सर्वे युद्धं कर्तुम् आगच्छन्तु तर्हि सा वृद्धा अस्ति सा वृद्धा किं करोति खड्गं ज्येष्ठपुत्रम् आह्वयति किं करोति ज्येष्ठपुत्रम् आह्वयति खड्गं ददाति स्वीकरोतु युद्धार्थं गच्छतु इति सः गच्छति सः सम्यक् युद्धं करोति सः 112 शत्रूणां हननं करोति किन्तु कालवशेन सः वीरगतिं प्राप्नोति सा माता द्वितीयम् आह्वयति वृद्धा अस्ति सा द्वितीयं पुत्रम् आह्वयति सा वदति खड्गं स्वीकरोतु युद्धार्थं गच्छतु तथा सः अपि मातरं प्रणामं करोति नमस्कारं करोति अनन्तरं युद्धार्थं गच्छति सः अपि सम्यक् युद्धं करोति 150 जनान् हननं करोति अनन्तरं सः अपि वीरगतिं प्राप्नोति माता तृतीयं पुत्रम् आह्वयति तर्हि तथापि सः अपि नमस्कारं कृत्वा गच्छति सः अपि सम्यक् युद्धं करोति किन्तु सः अपि वीरगतिं प्राप्नोति अनन्तरं यदा एषा 4थं पुत्रम् आह्वयति 4थः पुत्रः यः अस्ति तं यदा आह्वयति तदा जनाः आगच्छन्ति जनाः वदन्ति कि एनं मा प्रेषयतु एषः पुत्रः अस्ति एनं मा प्रेषयतु एषः एकः एव शेषः यदि एषः अपि वीरगतिं प्राप्स्यति तर्हि भवतीं रक्षयितुं कोऽपि नास्ति एषा एव भवत्याः लालनं पालनं करिष्यति अनन्तरम् एषः यदि वीरगतिं प्राप्स्यति तर्हि भवत्याः रक्षणं कोऽपि न करिष्यति तथापि सः न शृणोति सा वदति खड्गं स्वीकरोतु युद्धार्थं गच्छतु सः अपि तथा एव स्वीकरोति खड्गं स्वीकरोति नमस्कारं करोति मातृवन्दनं करोति युद्धार्थं गच्छति सम्यक् युद्धं करोति सः विजयं प्राप्नोति किन्तु अन्ते सः अपि वीरगतिं प्राप्नोति सा माता वृद्धा अस्ति सा उच्चैः रोदनं करोति इदानीं जनाः आगच्छन्ति जनाः वदन्ति इदानीं किमर्थं रोदनं करोति वयं तु पूर्वं सूचितवन्तः मा प्रेषयतु किन्तु तदापि भवती प्रेषितवती इदानीं किमर्थं रोदनं तर्हि सा वदति अहं मम 4 पुत्राः वीरगतिं प्राप्तवन्तः एतदर्थं न रोदनं करोमि मम युद्धार्थं 5मः पुत्रः नास्ति अतः रोदनं करोमि इति वृद्धा अस्ति एषा 5मः पुत्रः मेरे 4 मर गए उससे कुछ लेना नहीं लेकिन मेरा 5वां नहीं है इसलिए मैं रो रही हूँ ऐसा सामान्य कथा 4 पुत्राः 5मः नास्ति अतः रोदनं करोमि एषा सामान्य कथा इदानीं वयम् एकां कथां रचयामः मतलब हम एक दूसरी नई कथा बनाएंगे अहम् एकं वाक्यं वदामि भवन्तः तत्र वाक्यं योजयन्तु एकमेकं वाक्यं योजयन्तु किमर्थम् अस्तु एकः बालकः अस्ति न एकः
चिन्तयतु हा अच्छा सः जलं पिबति शिरस्त्राणि स्वीकृत्य विक्रेतुं गच्छति शिरस्त्राणि विक्रेतुं गच्छति विक्रेतुं गच्छति अनन्तरं ऑटो भी बेचने जा रहे अच्छा भ्रमणं करोति इदानीं सः शान्तः भवति कार्यालयं गच्छामि वरुणस्य द्विभ्राता अस्ति शिक्षकः कः हुआ अच्छा वरुणस्य भ्राता वो शान्तः तस्य पुत्रः अपि अस्ति भ्राता वरुणः अस्ति शिक्षकस्य भ्राता सः स्वयं शिक्षकः अस्ति इति उक्तवती सा तस्य भ्राता अपि शिक्षकः अस्ति सः वयः 28 अस्ति तस्य वयः 28 अस्ति सम्यक् युद्धमपि करोति ततः सः चेकोस्लोवाकियाः गच्छति एक मिनट जैसे प्रसंग आता है ना उससे हमें जोड़ना है नहीं तो टीचर बनता है उसके बाद टोपी लेके जाता है एकः मनुष्यः अस्ति सः भ्रमणार्थं गच्छति तत्र किं पश्यति अनन्तरं दृष्ट्वा किं करोति तदनन्तरम् एकमेकं नहीं तो शिक्षक होता है और टोपी पहनता है फिर वो कार्यालय में जाता है तथा न हाँ इदानीम् आरम्भः पृष्ठतः एकः चेत् एका महिला अस्ति किं करोति सा तत्त्वदर्शी अस्ति सा तत्त्वदर्शी अस्ति चतुर्दशी तत्त्वदर्शी अस्ति अच्छा तत्त्वदर्शी महिला तत्त्वदर्शिनी भवति तत्त्वदर्शिनी सा समुद्रतटं गच्छति वहाँ पे भी विचार करती है कि क्या तत्र विचारं चिन्तयति किं चिन्तयति अस्तु चिन्तयति अग्रे
इतोपि सन्ति किं कुर्मः नववाक्यानि वदन्ति नववाक्यानि नवीन वाक्य नववाक्यानि एकं द्वे त्रीणि अहं सप्तवादने पूजां करोमि मम एकः पुत्रः अस्ति एकः पुत्रः अस्ति मम अभियन्ता अस्ति अहम् अभियन्ता अस्मि अस्मि मम गृहे एकं श्वानः अस्ति एकः श्वानः अस्ति मम गावे गाय अस्ति धेनुः अस्ति धेनुः अस्ति मम नाम सिद्धेशः अस्ति सिद्धेशः अस्ति मम कार्यालयं विरारे अस्ति मम दक्षिणे तत्त्वदर्शी दक्षिणतः तत्त्वदर्शी अस्ति अतः घटी एवं समाप्तं मम नाम तत्त्वदर्शिः अहम् अभियन्ता अस्मि अहं ज्ञानस्य कृते संस्कृतं पठामि अहं संस्कृतं ज्ञात्वा संस्कृतेन वदिष्यामि मम जन्म अप्रिल् मासे अभवत् अहं प्रतिदिनं प्रातः 6:30 वादने उत्तिष्ठामि एप्रिल् मासे कदा वादने उत्तिष्ठामि सत्यं वदति पञ्चाशत् तिष्ठति अहं संस्कृतस्य पठामि